गतिः गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोर्मतिरस्ति गुरौ मम पाहि गुरो वक्रतुण्ड महाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। अधुना वाल्मीकि प्रार्थना क्रियते, सर्वे अपि मम सह पठन्तु। यस्मादियं प्रथमतः परमामृतौघ निर्घोषणी सरससूक्तितरङ्गिभङ्गिः गङ्गेवधूर्जटिजटाञ्चलितः प्रवृत्ता वृत्तेन वाक्तमहमादिकविं प्रपद्ये। नमो नमः, सर्वेभ्यः स्वागतम्। अद्य यथा प्रार्थना सूचयति तादृशं वयं वाल्मीकेः कथां शृणुमः। अद्य वाल्मीकि विषये किञ्चित् ज्ञातुं प्रयत्नं कुर्मः। अहं समर्था नास्मि, मम वाक् समर्था नास्ति। कालिदासः स्वयम् उक्तवान्, तितीर्षुर्दुस्तरं मोहात् उडुपेनास्मि सागरम् इति। तादृशः विनयशीलः सः भवति रामायणं दृष्ट्वा वाल्मीकिं दृष्ट्वा स्वकाव्यरचने। तादृशी एव ममापि स्थितिः अद्य वाल्मीकि विषये वक्तुं। कोऽपि समर्थः न भविष्यति। सः आदिकविः, प्रथम काव्यस्य रचयिता अस्ति। तस्य विषये वचनाय मम सामर्थ्यं नास्ति, तथापि मम वाणी म्यूट् जाता, क्षन्तव्याहम्। अधुना श्रूयते इति मन्ये। आम् आम्, ओ क्षन्तव्याहम्। मध्ये तत् म्यूट् जातं, स्वयमेव जातम्। अस्तु, अधुना प्रसिद्धसंस्कृतकवीनां परिचयः इति पाठे प्रथमपाठः अद्य। ह्यस्तनः केवलं परिचयः, भूमिका मात्रं, पीठिका मात्रम् आसीत्। अद्य साक्षात् वाल्मीकेः पाठः। वन्दे वाल्मीकि कोकिलम्। अत्र सर्वप्रथमं तस्य विषये कथां शृणुमः। जनाः अद्यतनकाले वदन्ति एक आइडिया जीवन को बदल देता है, वन आइडिया विल चेंज द लाइफ। अत्र वाल्मीकेः कथायां वयं पश्यामः यत् एकः प्रश्नः आसीत्। सः प्रश्नः तस्य जीवनं परिवर्तयति। कथमिति अद्य पश्यामः। सर्वे जानन्ति, अतः एनां कथाम् अहं संक्षेपेण वक्ष्यामि। तत्र कश्चन लुण्ठाकः आसीत्। सः वस्तुतः न लुण्ठाकः, ब्राह्मणजन्म आसीत्, किन्तु तस्य पद्धतिः परिवर्तिता आसीत्। सः कामवशात् अधिकं सन्तानम् उत्पन्नवान्। बहवः बालाः तस्य आसन्, शिशवः, सन्तान आधिक्यात्। सः चौरकार्यं करिष्यामि, कथम् अहं कुटुम्बस्य भरणं करिष्यामि इति भीत्या चोरः अभवत्। तदानीं सः पर्वतेषु वनेषु सञ्चरति स्म। यः कोऽपि सञ्चारकः तत्र गच्छति, तस्य धनम् अपहृत्य स्वस्य कुटुम्बस्य भरणं पोषणं करोति स्म। तस्य मनसि कस्यापि कृते लेशमात्रोऽपि करुणभावः नासीत्। तादृशी स्थितौ एकस्मिन् दिने सप्तऋषयः आगच्छन्। ते सर्वे तस्मिन् एव पथि गच्छन्ति स्म। गच्छन्तः वाल्मीकेः दृष्टौ पतिताः। यः तदानीं वाल्मीकिः नासीत्, केवलं लुण्ठाकः आसीत्, प्राचेतसः पुत्रः आसीत्। सः ब्राह्मणजन्म भूत्वापि चौर्यकार्यं यः करोति, तस्मिन् हस्ते ते सर्वे पतितवन्तः।
तत्र सः उक्तवान् साक्षात् एव सर्वाणि वस्त्राणि यत् सर्वम् अस्ति तत्सर्वं ददातु इति। ते उक्तवन्तः कुतः दातव्यम् इति। सः उक्तवान् मम कुटुम्बभरणपोषणकार्यं भारः मम उपरि अस्ति। अहं तत्र दायित्वं वहामि कुटुम्बस्य, अतः भवन्तः सर्वे मम दायित्वस्य पूरयितारः भवन्ति इति उक्तवन्तः। ते उक्तवन्तः एवं वा, एतत्तु पापाचरणं किल। सः वदति अहं पापाचरणं, किन्तु किं करवाणि, मम दायित्वं तु अहं निर्वहामि, झटिति ददातु इति। ते उक्तवन्तः पापाचरणे किं येभ्यः प्रश्नः आसीत्। कः प्रश्नः? येभ्यः त्वं पापमाचरसि किं ते तव पापभागिनः भविष्यन्ति, पापेन किं भवति, नरकप्राप्तिः भवति, नरके पतन्ति जनाः, कथं त्वं नरके एकाकी गमिष्यसि उत ते सर्वे त्वया सह आगमिष्यन्ति इति तेषां प्रश्नः आसीत्। अस्तु, सः अपि चिन्तितवान्, ओ एवं वा, सत्यं किल, ते सर्वे अवश्यम् आगमिष्यन्ति, तेषां कृते एव किल अहम् एतत् सर्वम् आचरामि इति। सः गत्वा गृहे पृष्टवान्, तथापि ते उक्तवन्तः नैव, वयम् एवं न स्वीकुर्मः, गृहं गत्वा पृष्ट्वा आगच्छतु, तावत्पर्यन्तम् अत्रैव तिष्ठामः इति। सः गत्वा एनं प्रश्नं पृष्टवान्, यो मया प्रतिदिनं क्रियते पापसञ्चयः, यूयं तद्भागिनः किं वा नेति वेति पृथक् पृथक् वदत, सर्वे वदन्तु के मया सह आगमिष्यन्ति इति। ते उक्तवन्तः कुतः वयम् आगमिष्यामः, दायित्वं तु तव, त्वं किं कृत्वा अस्माकं कुक्षि पोषयसि इति, भरणं करोषि इति तव दायित्वम्, अस्माकं नास्ति इति। तेन सह तस्य वैराग्यं झटिति वैराग्यभावः प्राप्तः। स झटिति ऋषीणां समीपे आगत्य उक्तवान्, क्षन्तव्योऽहम्, अहं महान्तं पापम् आचरितवान्, अतः भवन्तः मां मार्ग उपदेशं कुर्वन्तु इति। ते अध्यात्म रामायण पुस्तकदिशा अस्मिन् पुस्तके कथा अस्ति, तद् दिशा ते किं कृतवन्तः, मरा इति उपदेशं कृतवन्तः। ते उक्तवन्तः तव मार्गदर्शनम् अनेन एव भविष्यति, वयं किमपि कर्तुं न पारयामः, न इष्यते अपि, त्वया एषः मन्त्रः त्वया जप्यः तावदेव, तेन तव मार्गदर्शनं स्वयं भविष्यति इति। सः विरक्तः सन्, सः प्रश्नः तादृशः आसीत्, तत् समाधानं तादृशम् आसीत्, सः उपविश्य न उत्थितवान् पुनः। सहस्रयुगकालः अतीतः, तावत्पर्यन्तं स न उत्थितवान् तस्मात् स्थानात्। तस्य उपरि वल्मीकाः अपि सर्वे ते आगताः, सर्वं तस्य उपरि आगतं। सः तस्मिन् अन्तः उपविश्य मरा इति वदन् एव स्थितः तावत्पर्यन्तं। पुनः ते सप्तर्षयः तस्मिन्नेव मार्गे गच्छन्तः एनं दृष्ट्वा, अस्य स्वरं श्रुत्वा, हे वाल्मीके बहिरागच्छ इति उक्तवन्तः। तदारभ्य तस्य नाम वाल्मीकिः इति आगतम्। सः एव अस्माकं रामायणस्य रचयिता, अस्माकं हीरो, इण्डियन् हीरो वर्तते किल, हीरो द्वयं वर्तते अस्माकं, के रामः एकः, कृष्णः अपरः। अतः रामस्य चरितं स रचितवान्। तस्य भूमिकारूपेण एव द्वितीयां कथां शृणुमः। एकः शापः आगतः, सः काव्यरूपेण परिवृत्तः। तत् कथम् इति अपि भवन्तः सर्वे जानन्ति, केवलं औपचारिकतया कथां वदामि। एषः वाल्मीकिः बहिरागत्य मुनिवृत्तिम् अवलम्ब्य स्वस्य आश्रमं निर्मीय तत्र निवसति स्म, प्रतिदिनं तपः आचरति स्म। तस्य शिष्याः अपि केचन अभवन्। महानुभावं ये केऽपि पश्यन्ति, मार्गदर्शनम् इच्छन्तः तस्य समीपं गच्छन्ति, ते आह्वयन्ति तम्, अवश्यम् अस्माकं मार्गदर्शनं कुर्वन्तु महाप्रभो इति वदन्ति। ये के इच्छन्ति तादृशाः केचन तेन सह वसन्ति स्म। ते सर्वे मिलित्वा एकस्मिन् दिने तमसा नदीतीरं गतवन्तः। तत्र गत्वा सः प्रकृत्या, तस्मिन् दिने प्रकृतिसौन्दर्यम् अत्यधिकम् अद्भुतम् आसीत्।
अत्यधिकम् आकर्षकमासीत्। तेन मुनिवृत्तिः, सः मुनिः अपि आकृष्टः आसीत्, प्रभावितः आसीत्। तेन सः किं कृतवान्, अहो तत् कियत् सौन्दर्यं, स्नानमपि त्यक्त्वा सः पश्यति स्म इतः ततः, कियत् सुन्दरमस्ति इति, वृक्षान् पश्यति, सर्वं तेन आकृष्टः, अभिभूतः आसीत् तया भावनया। तदानीम् एव कश्चन पक्षी आसीत्, सः पक्षी किं करोति, तस्य प्रियया सह क्रीडां करोति स्म, प्रियः च तत्र स्तः। तदानीमेव सपदि एकः बाणः आगत्य विद्धवान्, कं, तत्र नरपक्षिं विद्धवान्। पक्षी इति पक्षिणी तस्य, सः प्राणं, सपदि एव प्राणत्यागः अभवत्। तेन सा पक्षिणी, तस्य पक्षिणः पत्नी सा रोदिति स्म। तत् रोदनं श्रुत्वा वाल्मीकेः हृदयं भिन्नम् अभवत्, छिन्नाभिन्नम् अभवत्, भिन्नं छिन्नं च अभवत्। तेन सः झटिति किमुक्तवान्, तदेव प्रथमं काव्यम् अवातरत् भूमौ। मानिषाद प्रतिष्ठां त्वमगमः शाश्वती समाः, यत् क्रौञ्च मिथुनादेकमवधिः काममोहितं, क्रौञ्च मिथुनात् एकं त्वं हतवान् इति कृत्वा त्वं शाश्वतमपि त्वम् अपकीर्तिं गमिष्यसि। सत्यं किल, अद्यापि वयं सर्वे तं व्याधं न दृष्टवन्तः, किन्तु स्मरामः किल, वाल्मीकिः यां बाधाम् अनुभूतवान्, यां पीडाम् अनुभूतवान्, वयमपि तदेव वारं वारम् अनुभवामः। तस्य कथां शृण्वन्तः वयमपि तं व्याधं शपामः अपि। तादृशं किमभवत्, तत्र शापः गतः, वाल्मीकि हृदयं पुनः स्वस्थतां प्राप्तं, सः स्नानं कृत्वा पुनः तत्र आश्रमं प्राप्तवान्। आश्रमं प्राप्य भरद्वाजः इति कश्चन तस्य शिष्यः आसीत्। सः तत् यदा गुरुः एनं श्लोकम् उक्तवान्, तदानीं सः किं कृतवान्, तत् लिखित्वा अथवा स्मरणे स्थापितवान्, लिखित्वा न, किन्तु लेखनसामग्री तु न नीयते किल स्नानार्थम्, अतः सः स्मरणे स्थापितवान्। किमुक्तवान् अहं, तत्र किञ्चित् सर्वं लयबद्धं किञ्चित् आसीत् इति वाल्मीकिः वदति। झटिति भरद्वाजः स्मारयति, एनं श्लोकं भवान् उक्तवान् गुरुदेव इति। तदानीं सः महान् आनन्दे भवति, तस्य दैनन्दिनं कार्यं सर्वं करोति। तदानीं ब्रह्मा आगत्य तस्य मार्गदर्शनं करोति। एषः एकः शापः, यः प्रथमकाव्यम् अभवत् इति। द्वितीय, एतत् न आभाणकं न दन्तकथा, किन्तु सत्यकथा इत्येव उच्यते, यतोहि अस्य आधाराः रामायणे एव सन्ति इति। अस्य जन्मादिविषये अधिकं न ज्ञायते, किन्तु ये आधाराः सन्ति, अधुना एव उक्तं, ब्राह्मणजन्म आसीत्, पूर्वजन्मसंस्कारवशात् सः लुण्ठाकः जातः। पुनः एकस्यां कथायां मुनिः नारदः अस्ति इति, कस्यांचित् तु सप्तर्षयः सन्ति इति। यः कोऽपि वा भवतु, प्रश्नस्तु स एव आसीत्, तव पापवृत्तौ किं, तव गृहे ये स्थिताः ते किं सहभागिनः भवन्ति। एषः प्रश्नः सर्वैः चिन्तनीयः। यदा कदापि भवन्तः चिन्तयन्ति एतत् सर्वं कर्तुं शक्यते इति, एतादृशः इट् इस् आल् अलौड्, एतत् सर्वं शक्यते इति ये चिन्तयन्ति, ते सर्वदा स्मरणे स्थापयेयुः वाल्मीकेः कथाम्। अत्र दन्तकथा नाम अस्य आधारः, यस्याः कथायाः आधारः न भवति, केवलं जनाः वदन्तः सम्प्रदाये अग्रे परम्परायाम् एवमेव आगच्छति। अस्माकं पिता तदुक्तवान्, वयं वदामः, अस्माकं बालकाः अपि, सन्तानमपि तदेव वदति इति, तादृशी कथा दन्तकथा इति। पुनः जीवने परिवर्तनम् अभवत्, रामनाम जपं कृतवान्, तत्र वाल्मीकि ऋषित्वं प्राप्तवान्। अस्य देशकालविषये किञ्चित् वदामः अधुना। देशः कुत्र नाम तमसा नदी तटे इति अस्ति रामायणे। तमसा नदीतीरः इति, गङ्गातीरः इत्यपि अस्ति।
तमसा गंगा अन्ये नद्यौ वा तस्य गंगायाः एव तमसा भागवः इति किमपि पठितवती अहं। पुनः कुत्रापि आधारः लभ्यते चेत् अहं स्थापयामि अत्र, नो चेत् अग्रे वक्ष्यामि। यदि तमसा नदीतटे तस्य आश्रमः आसीत्। एषः अस्य कालविषये कापि चर्चा न भवति, यतोहि असौ रामायणसमकालिकः कविः अस्ति। रामायणे उत्तरकाण्डे अस्य प्रसक्तिरागच्छति, यत्र सः स्वयमेव आगत्य लवकुशौ सः रामाय परिचयं दत्त्वा कारयित्वा सः वदति, प्राचेतसोऽहं दशमः पुत्रो राघवनन्दना इति। अहं प्राचेतसः अस्मि, प्रचेतसः पुत्रः अस्मि इति। प्रचेताः इति प्रथमा विभक्तिरूपं भवति, प्रचेतस् इति तत्र प्रातिपदिकं भवति, अतः प्रचेतसः इति षष्ठी विभक्तिर्भवति। पुनः किमुक्तवान्? न स्मरामि अनृतं वाक्यं इमौ तौ पुत्रकौ। सः वदति, अहं तु मुनिरस्मि, अतः एवं मिथ्या न वदामि इति वदति। रामायणस्य रचनाकालः, अधुना अयं रामायणसमकालिकः इति किल, अधुना रामायणस्य रचनाकालः कदा इति प्रश्नः भवति। भारतीयानां कालगणना अपरा भवति, पाश्चात्यानां कालगणना अपरः भवति। यतोहि वयं किं कुर्मः, तत्र इतिहास्य पद्धतौ भाग्येन वा दुर्भाग्येन वा एतत् घटितमस्ति। तेषाम् अपि मतं स्वीक्रियते, अन्ये ये उक्तवन्तः एवम् अनेन उक्तम्, एवम् अनेन उक्तम् इति नामोच्चारणपूर्वकं तेषाम् अभिमताः, तेषाम् अभिप्रायाः उच्यन्ते। तत् सर्वम् अस्माभिः गणयितुम् आवश्यकता नास्ति, किन्तु मुख्यविषयान् जानीमः। अस्माकं पद्धतौ तु रामस्य जन्म त्रेतायुगे आसीत्। रामः त्रेतायुगे, अस्माकं चतुर्युगकालः किल, चत्वारः युगाः सन्ति, सत्ययुगः वा कृतयुगः इति उच्यते। त्रेतायुगः द्वितीयः, द्वापरयुगः तृतीयः, कलियुगः चतुर्थः। अधुना वयं कलियुगे स्मः। तस्मात् कालात् आरभ्य गणयामश्चेत् एतावत् कालं भवति इति तत्र सर्वम् उक्तं किल। द्वापरयुगकालः एतावन्तः वत्सराः, कलियुगवर्षाः। अतः निष्कर्षः एतेभ्यः एषा संख्या भवति, एतस्मात् पूर्वं रामायणकालः अस्ति इति। वैदेशिकानां तु कुत्र कदा अस्ति, 800 अथवा 900 वर्षाणि पूर्वं, BC इति उच्यते किल, बिफोर् कामन् एरा, BCE, तदानीम् अभवत् इति वैदेशिकाः वदन्ति। केचन तु 500 इत्येव वदन्ति, किन्तु तत् सत्यं नास्ति इति तिलकमहोदयेन साक्ष्य आधारेण निरूपितम् अस्ति। अतः अस्माकं कालगणना, साम्प्रदायिककालगणना तु एषा अस्ति। अत्र तु विदेशिकानाम् अस्ति। यत्किमपि भवतु, यत्किमपि भवतु, बहुभ्यः वर्षेभ्यः पूर्वम् इयं कथा घटिता अस्ति। अतः इतोपि किञ्चित् वयं केवलम् अहं झटिति वदामि, अत्र अधिकविस्तारः न अपेक्ष्यते। केवलं 4 बिन्दवः सन्ति अत्र, तत्सर्वं पश्यामः। केचन वदन्ति बुद्धस्य पूर्वतनः न भवितुमर्हति, रामायणकालः तत्तु अनन्तरमेव, पश्चात् कालिका घटना एव, घटनाक्रमः एव अयं भवति इति वदन्ति। किन्तु तत्र सत्यता नास्ति, यतोहि बुद्धस्य वा बौद्धानां वा जैनानां वा प्रत्यक्षं वा परोक्षं वा किमपि रामायणे न लिखितमस्ति। अतः तत्र दृष्ट्वापि कियदपि पर्यन्तं वयम् अन्ततो गत्वा पश्यामः चेदपि तत्र किमपि न लभ्यते अस्माभिः। अतः अन्यत्र वर्तते, किन्तु पश्चात्कालिके अष्टमशतके वा तदानीं वा किञ्चित् दृश्यते, बौद्धानां प्रसक्तिरस्ति, बौद्धभिक्षुः आगतः इति किञ्चित् मत्तविलासप्रहसनं तत् किञ्चित् अस्ति, तत्र लिखितं, साक्षादपि काव्यानि सन्ति, तत्र काव्येषु किञ्चित् अपि आगच्छति। अत्र तादृशं किमपि रामायणे नास्ति। अतः पुनः कौशाम्बी, कान्यकुब्जम् इत्यादि काम्पिल्यनगरं सर्वेषां नगराणां नामानि आगच्छन्ति, किन्तु पाटलिपुत्रस्य नाम रामायणे नास्ति।
तस्मिन्नेव प्रान्ते अयोध्या अस्ति किल, तत्रैव पाटलीपुत्रमस्ति, अतः तदानीं वक्तव्यमासीत् वाल्मीकिना, किन्तु स न उक्तवान् इति। तस्मात् पाटलीपुत्रप्रदेशस्य डेवलप्मेंट विकासः अभवत् किल, तस्मात् पूर्वम् एव रामायणकथा घटिता इति। ततः पूर्वमेव एषः अन्यः। पुनः तृतीयनिरूपणं किमस्ति, आधारबिन्दुः कः अस्ति इत्युक्ते साकेतः इति अयोध्यायाः नाम पश्चात्कालिकैः सर्वत्र प्रयुक्तमस्ति। बौद्धाः, जैनाः, यवनाः, पाणिनिः अपि साकेतशब्दं प्रयुक्तवन्तः, किन्तु वाल्मीकिः क्वचिदपि साकेतशब्दं न प्रयुक्तवान्। अतः एतस्मात् पूर्वमेव रामायणः अभवत्। रामायणस्य कालः एतस्मात् पूर्वम् इति निश्चीयते। रामायणे मिथिला विशाला पृथक् राज्ये स्तः, किन्तु बुद्धकाले वैशाली इति ते द्वे अपि नगरे सङ्घटिते आसीत्, अतः तस्मात् पूर्वं रामायणम् आसीत्। एवम् अहं ह्यः उक्तवती किल, कथं निष्कर्षः क्रियते इति, आन्तरिक साक्ष्याधारैः बाह्यसाक्ष्याधारैः कथम् उच्यते इत्यस्य निरूपणाय एव एतत् सर्वं वदामि। एतस्मात् द्वौ बिन्दौ वा एवं किमपि एकः वा लिखन्ति चेदपि अलम्। एतत् केवलम् अस्माकं ज्ञानाय एव। इतोपि बहु चर्चा भवति, पुस्तकानि एव लिखितानि अस्मिन् विषये, अतः तादृशं किमपि अस्माभिः न चिन्तनीयं। सर्वं स्मरणे कथं स्थापयामः इति सर्वं मास्तु, केवलं ज्ञानाय एतत् अस्तु। पुनः एतत् सर्वं प्रागेव, अतः एतेषां कालाः अवश्यं ज्ञायते। साकेत नाम कदा अभवत्, पाटलीपुत्रं कदा अभवत्, एतस्य सर्वस्य कालः ज्ञायते। अतः एतस्मात् पूर्वमेव रामायणकथा अभवत् इति ज्ञायते अस्माभिः। अधुना अनुबद्धः अधिपः कः, श्रीरामः एव साक्षात्। श्रीरामेण सह एव वाल्मीकिः जीवितवान्, किन्तु तस्य राज्ये वा तस्य प्रासादे वा न अभवत्। सः तस्य मुनिवृत्तिमाचरन् सः कुत्र क्वचित् वने स्थितवान्। श्रीरामस्तु स्वस्य प्रासादे राजभवने सः आसीत्। वाल्मीकि कथा श्रोतांसि कानि कानि भवन्ति इति स्कन्दपुराणे एकत्र आगच्छति, पुनः वाङ्मये कृत्तिवासाख्ये रामायणे आगच्छति, पुनः अध्यात्मरामायणे, तस्मात् एव अहं कथां श्रावितवती, पुनः भविष्यपुराणे अपि आगच्छति, आनन्दरामायणे अपि वाल्मीकेः प्रसक्तिः अस्ति। कवेः महत्त्वम्, अयं विषयः बहु क्लिष्टः। कवेः महत्त्वं वयं कथं वक्तुं पारयामः। यः स्वयं रामकथाम् उक्तवान्, यः स्वयम् अवतारकथाम् उक्तवान्, विष्णुः स्वयमेव अवतारं धृत्वा यः अक्षिगोचरः नास्ति, यः केवलं मुनिभिः ध्यानमात्रे एव तादृशे लीनस्थितौ एव सः तादृश्यां सः दृश्यते, तस्य विषये अयं लिखितवान्। सः महाविभूतिः आकारं धृत्वा भूमिम् आगतवान्, तस्य कथां लिखितवान् अयं महर्षिः। कियती शक्तिः भवेत् तत्र अन्तः, कियत् तपः अभवत् इति एकवारं चिन्तयन्तु मनसि। तं प्रार्थयित्वा अग्रे गच्छामः। अत एव सः सहस्रयुगपर्यन्तं तपः आचरितवान्। सहस्रनाम अनन्त इति अर्थकः। सहस्रनाम केवलं 1000 इति न, अनन्तार्थकः अपि। बहुकालं यावत् सः तपः आचरितवान् वाल्मीकि। अत एव तस्य आदिकवि पदवी लब्धा, रामायणस्य प्रणेता सः अभवत् इति तस्य कीर्तिः आचन्द्रतारार्कं तिष्ठति अवश्यम्। मानिषाद इति लौकिकसंस्कृते प्रथमः श्लोकः। अत्र कश्चन सन्देहः आगच्छति, किम् अयं प्रथमः श्लोकः लिखितः तस्मात् पूर्वं किमपि संस्कृते नासीत् वा? अस्य प्रश्नस्य ह्यः एव मया समाधानं दत्तमासीत्। किमुक्तवती अहं, वैदिकलौकिक इति द्वौ स्तः इति। तत्र वैदिकसाहित्यम् अनन्तमासीत्, अनन्तवेदराशिः अनन्ता अस्ति।
तत् सर्वम् आसीत्, किन्तु लौकिक केनापि मनुष्येण किमपि रचनं न अभवत्। तत्र वाल्मीकि रामायणेव प्रथमम्। एतत् कथं ज्ञायते? तस्मात् पूर्वं किं भवेत्? पुस्तकं तत् लुप्तं भवेत् प्रायः। अस्माभिः न ब्रिटिश् ते सर्वे आगतवन्तः किल, तत् ते सर्वं नीतवन्तः, किमपि स्यात्, तत्र लुप्तं स्यात्, किमपि अभवत्, एवं चिन्तयामः चेत् तत्रापि समाधानं भवति। यदि वाल्मीकिः आदिकवि न अभविष्यत्, यदि आदिकाव्यं न अभविष्यत् रामायणं, तर्हि अन्यत् किमपि पुस्तकमस्ति चेत् तस्य नाम अवश्यं प्रस्तूयते कविभिः, अनन्तकालिक कविभिः अवश्यं तन्नाम प्रस्तूयते स्म, किन्तु न प्रस्तुतम् इति कृत्वा रामायणमेव आदिकाव्यत्वेन कालिदासः अपि उक्तवान्, आनन्दवर्धनः अपि उक्तवान्, ते सर्वे उक्तवन्तः किल। अतः अस्मात् ये पूर्वं सन्ति, पूर्वकालिकाः कवयः सन्ति, ते सर्वे एतदेव विषयं, एनमेव विषयं वारं वारम् उक्तवन्तः इति आदिकाव्यत्वं रामायणेन एव प्राप्यते। पुनः अस्य केवलं कवेः महत्त्वं केवलं श्लोकद्वये वयं जानीमः। यः पिबन् सततं रामचरितामृतसागरम् अतृप्तस्तं मुनिं वन्दे प्राचेतसमकल्मषम्। यः रामनामचरितामृतसागरं सागरं पिबन्, पश्यन्तु, चरिता अमृतमेव न पिबति, अमृतस्य सागरं पिबति, सः पिबन्नपि अतृप्तः अस्ति, यतोहि सागरं किल, सागरः किल, अतः तत् पीत्वापि तस्य तृप्तिः न भवति। तादृशं मुनिमहं वन्दे, अकल्मषं, कल्मषहीनः, यतोहि तपः आचरितवान्, तपः आचर्य सः कल्मषरहितः अभवत्। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकि कोकिलम्। यः कविता शाखाम् आरुह्य, कश्चन वृक्षः अस्ति कल्पितः अनेन कविना, यः कोऽपि एनं श्लोकं लिखितवान्, सः किं वदति? वृक्षं कश्चित् सः कञ्चित् चिन्तयति, चिन्तयित्वा वदति, तस्मिन् वृक्षे एकस्यां शाखायाम् उपविश्य अयं मुनिः कोकिलः भूत्वा कू कू इति रामनाम जपति इति, मधुरं मधुरं जपति इति वदन्ति। अस्तु, कृतिपरिचय। अधुना रामायणकृतेः परिचयं वयं प्राप्नुमः। अत्र साहित्यविभागः, इतिहासः कः इति ह्यः एव मया उक्तं। किमुक्तं? धर्म अर्थ काममोक्षाणां विषये कथारूपेण यत्र उच्यते सः इतिहासः इति, एवं रूपेण आसीत् इति ज्ञापयन् इतिहासः भवति। पुनः तत्र ग्रन्थ अन्तर्भागः 7 काण्डाः सन्ति। पुनः वदामि, 7 काण्डाः सन्ति रामायणे। 500 सर्गाः। 500 कुतः वदामि? उप इति इत्युक्ते तत्र भिन्नाः प्रतयः भवन्ति। तत्र बाम्बे एडिशन्, बेङ्गाल् एडिशन् इति द्वयम्, एकं दाक्षिणात्यं वा पुणे, किं बाम्बे बेङ्गाल् इति एकमन्यत् अस्ति। तत्र 3 रिसेन्शन्स् भवन्ति रामायणस्य, अतः 500 इति, क्वचित् 600 अपि सन्ति। 24,000 श्लोकाः, 24,000 श्लोकाः तत्र सन्ति। कतिपय कुत्र कुत्रापि क्वचित् अधिकश्लोकाः अपि दृश्यन्ते। काण्डानां नामानि भवन्तः जानन्ति एव, झटिति पश्यन्तु। बालकाण्डः, अयोध्याकाण्डः, अरण्यकाण्डः, किष्किन्धाकाण्डः, सुन्दरकाण्डः, युद्धकाण्डः, उत्तरकाण्डः इति तत्र सर्गाणामपि संख्या दत्ता। एषा संख्या गीता प्रेस् इत्येतेषां पुस्तके यादृशी संख्या दत्ता अस्ति, तादृशी एव अस्माभिः स्वीकृता अस्ति। प्रायः ये साम्प्रदायिकाः सन्ति ते गीता प्रेस् पुस्तकानि उपयुञ्जन्ति, अतः एषा संख्या एव मयापि स्वीकृता अस्ति। अस्तु, पूर्वरङ्गः कश्चन अस्ति, प्रत्येकं। अस्तु,
वाल्मीकिना श्लोकरचनं कृतं मानिषाद इत्यादि। ततः अग्रे किम् अभवत्, ब्रह्मा आगतवान्। ब्रह्मा आगत्य किं कृतवान्, सूचनां कृतवान्, अयं श्लोकः त्वया उक्तः, त्वं शप्तवान् तं व्याधम् इति, दुःखी मा भो, त्वं दुःखितवान्, दुःखं मा अनुभव, दुःखस्य विषयः अस्मदेव नास्ति अत्र। त्वं अनेनैव छन्देन त्वं छन्दसा क्षन्तव्य, अनेनैव छन्दसा त्वं रामकथां मनोरमां कुरु इति आदिष्टवान् सः। अयं प्रसङ्गः बालकाण्डे आगच्छति। द्वितीये सर्गे पुनः सः शक्तिमपि ददाति, केवलं लेखनं कुरु इति कृत्वा न गतवान् ब्रह्मा, तस्मै शक्तिमपि दत्तवान्। तच्चापि अविदितं सर्वं विदितं ते भविष्यति। अयमेव प्रश्नः यः आसीत्, यः मया पृष्टः, सर्वं कः ज्ञातवान्, कः कविः आसीत्, यः सर्वं पात्राणां मनसि अन्तः किमस्ति इत्यपि कः ज्ञातवान् इति अहं पृष्टवती। तस्य प्रश्नस्य अत्र समाधानं वर्तते। पुनः आशीरपि दत्तवान्। कथं, कीदृशम् आशीर्वादं दत्तवान्, यावत् स्थास्यन्ते गिरयः सरितश्च महीतले तावत् रामायणकथा लोकेषु प्रचरिष्यति। किम् आवश्यकं, कोऽपि कविः अस्ति चेत् चिन्तयन्तु, किम् अन्यत् आवश्यकं तस्मै। यावत् आचन्द्रतारार्कम् इति उच्यते किल, तादृशः आशीर्वादः तेन मुनिना ब्रह्मणा साक्षात् प्राप्तः अस्ति। सर्वप्रथमं रामायणस्य गानं के कृतवन्तः, एनां कथां मुनिः विरचितवान्। ततः किं कृतवान्, कुशलवौ, कौ एतौ, रामस्यैव पुत्रौ एतौ किं कृतवन्तौ, वाल्मीकेः आश्रमे एवमेव बालचापल्येन खेलन्तः इतस्ततः भ्रमन्तः। सः मुनिः तदानीमेव यदा सीता महादेवी तत्र आसीत्, तस्य आश्रमे सा वसति स्म, बालौ संस्थाप्य, यमलौ बालौ संस्थाप्य सा तत्र वसति स्म। तदानीमेव वाल्मीकिः इदं काव्यं विरचितवान्। विरच्य तूष्णीं न स्थितवान्, सः कुशलवाभ्याम् एनां कथां श्रावितवान्। तौ झटिति तत्सर्वं स्मृतौ संस्थाप्य किं कृतवन्तौ, सम्यक् गीतवन्तौ। यत्र कुत्रापि गच्छति, रामायणे महत्सुन्दरं वर्णनम् अस्ति। कुशलवौ यदा गायतः तदानीं मुनयः कथं भावयन्ति स्म, जनाः कथं शृण्वन्ति स्म इत्यस्य बहु सुन्दरं वर्णनं वर्तते। अवश्यं पठन्तु रामायणम्। अस्तु, कुरुतेः विशेषान् पश्यामः अधुना। गायत्री मन्त्र अक्षरनिबद्धः, एतत् सर्वं ज्ञायते भवद्भिः। प्रत्येकं सहस्रतमः श्लोकः गायत्री मन्त्रस्य एकैकेन अक्षरेण आरभ्यते। तत् मया न वक्तव्यमस्ति, गायत्री मन्त्रः वक्तव्यः नास्ति, अतः न वदामि, सर्वे जानन्ति तत्र अक्षराणां विन्यासः तादृशमेव। अतः रामायणस्य वेदत्वम् अस्ति, साक्षात् वेदः अस्ति। वेदवेद्ये पुरे पुंसि इति उच्यते किल, जाते दशरथात्मजे, स वेदः प्राचेतसः आसीत्, साक्षात् रामायणात्मनः। कुतः वेदः अस्ति नाम, वेदस्य मन्त्रः तत्र निबद्धः अस्ति अन्तः इति कृत्वा वेदस्य स्थानं तेन रामायणेन प्राप्तमस्ति। अत एव अस्य पारायणेन पुण्यविशेषः लभ्यते। अधुनापि जनाः रामायणनवाहं रामायणसप्ताहं कुर्वन्ति, तत्र सर्वान् अध्यायान् पठन्ति, सपदि उपविश्य 6 घण्टाकालं 7 घण्टाकालं विना उत्थानं ते सर्वे उपविश्य पठन्ति। तेन पठनेन महान् आनन्दः लभ्यते, इष्टपूर्तिः भवति, इच्छापूर्तिः। यत् इष्यते अस्माभिः, एका इच्छा अस्ति मम हृदये, अहं वृत्तिः प्राप्य मया, नो चेत् धनं प्राप्तव्यम् इति यः काचित् इच्छा भवति, रामायणपाठं कृत्वा तत् पूर्यते, अवश्यं सा पूर्यते इति। एकैकम् अक्षरं पुंसां महापातकनाशनम् इति तस्मिन्नेव ग्रन्थे लिखितम् अस्ति।
पुनः प्राचुर्यं कथमस्ति रामायणस्य केवलम् अस्माकं देशे एव अस्य प्राभवं वर्तते वा न रामायणं देशविदेशेषु अपि बहु तत्र बहवः भेदाः सन्ति वाल्मीकिरामायणस्य अन्येषां बौद्धानां जैनानां रामायणे कथान्तरमस्ति तत्सर्वम् अधुना मास्तु विदेशेषु अपि व्याप्ता कस्मिन् देशे गता किं देशं गतः कं देशं गतवान् इति उक्ते टिबेट् चीन मंगोलिया थैलैंड कंबोडिया इति उच्यते काम्बोजिया इति उच्यते काम्बोज देशः बर्मा सिंहळ इंडोनेशिया इत्यादिषु सर्वत्र व्याप्तिरस्ति स्कन्दपुराणे रामायणस्य प्रशंसा एवं लिखिता अस्ति रामायणं नाम परन्तु काव्यं पुण्यपदं वै शृणुतद्विजेन्द्राः यस्मिन् श्रुते जन्मजरादिनाशो भवत्यदोषः स नरोच्युतः स्यात् रामायणं पठित्वा कियत् पुण्यं लभ्यते इति तत्र लिखितम् अस्ति अस्तु कृतेः महत्त्वं पश्यामः अत्र भारतीयानां धार्मिक नैतिक गार्हस्थ्यं नाम गृहस्थजीवनस्य आदर्शः कथं रामः अस्ति सः पतिः पुत्रः भ्राता स्वामी राजा सर्वाणि पात्राणि स पोषयति तस्य सविधे ये जनाः सन्ति समीपतमाः ते अपि आदर्शभूताः सन्ति ते अपि अनुसरणीयाः सन्ति अनुसरणीयचरिताः सन्ति हनुमान् महान् सेवकः सीता महापत्नी अस्ति धर्मशीलिनी पत्नी अस्ति सा धर्मशीला अस्ति सा पुनः लक्ष्मणः आदर्शभ्राता अस्ति एवं सर्वम् आदर्शत्वेन परिपूर्णमस्ति रामायणम् पतिपुत्रोः सोदराणां सर्वेषामपि धर्माः तत्र सम्यक् उक्ताः अद्यतनकालेपि पश्यामः सुन्दराकाण्डे मैनेजमेंट टेक्निक्स् इति एंटी डिप्रेशन टेक्निक्स् इति साइकोलॉजिकल एस्पेक्ट्स इन रामायण इति सर्वं पठामः अधुनातनकालेपि रामायणस्य कियती प्रासंगिकता अस्ति इति एकवारं चिन्तयन्तु अधुनापि अस्माकं शिक्षण उपयोगी सामग्री बहवी वर्तते तत्र उपयोगिनी सामग्री अस्ति अस्तु अयम् इतिहासो वा इदं महाकाव्यं वा पुराणः वा पुराणम् इति प्रश्नः अस्ति किं समाधानं चेत् सर्वमपि इतिहासः अपि अस्ति यतोहि कथा वास्तविकी संघटिता अस्ति वाल्मीकेः मनसि तत्सर्वम् अनुभूत्या लिखिता अस्ति अतः कथा वास्तविकी इतिहासः अस्ति घटितम् अस्यां भूमौ रामः अवतारपुरुषः आगतः सर्वं संघटितमतः इतिहासः पुनः महाकाव्यं कथं महाकाव्यमिदम् इति चेत् कान्तासंहिततया नाम इदं कुरु इदं मास्तु इति न वदति एवं कृते सति एवं भवति इति वदति तदेव काव्यलक्षणं किल कान्ता यथा प्रिया प्रियतमा यथा वदति तदानीम् अस्माकं श्रवणेच्छा भवति यः अपि प्रियतमः व्यक्तिः भवति यः कोऽपि भवति सः वदति चेत् अस्माकं तत्र रुचिर्भवति तत्र धर्म उपबोधः कृतः किन्तु साक्षात् न कृतः इति महाकाव्यत्वमपि अस्ति अलङ्काररसादयः अपि सन्ति सम्यक् निबद्धाः अन्तः पुनः पुराणमपि यतोहि उपकथाः सन्ति उपाख्यानानि सन्ति कृतेः टीकाः झटिति पश्यामः अमृतकटकटीका नागोजी भट्टस्य सर्वेषां गोविन्दराजस्य सर्वमस्ति पश्यन्तु अवश्यम् एषा सामग्री तु दीयते भवद्भ्यः तत्र तदानीं पठितुं शक्यते अस्तु एते सर्वे सन्ति बह्व्यः टीकाः इतोपि सन्ति येषां नामानि येषां रचयितारः न ज्ञायन्ते ये कर्तारः सन्ति तेषां नामानि अपि न ज्ञायन्ते तादृश्यः टीकाः प्राचीनाः अपि प्राचीनलेखलिखित हस्तलिखितभाण्डागाराः सन्ति तत्र सन्ति बहूनि व्याख्यानानि सन्ति रामायणस्य अनन्त चिन्तनं प्राचरत् तदारभ्य त्रेतायुगमारभ्य अद्यावधि चिन्तयन्तु एतावन्तः वर्षाणि एतावन्तः वत्सराः गताः कियत् चिन्तनं प्रचलितं
कियन्तः विषयाः तत्र चर्चिताः इति एकवारं चिन्तयन्तु। अत्र मुख्यस्त्रीपुरुषाणां परिचयः सर्वे जानन्त्येव, श्रीरामः, सीता, रावणः इति सर्वे सन्ति। पुनः अस्य मतधर्मः तु मतधर्मः यः उक्तः मया रिलीजियन् इति अर्थे मया प्रयुक्तः। मतधर्मः नाम कः? नाम इष्टदेवता कः इति। अस्य वैष्णवः वा, शैवः वा, शाक्तः वा, गाणापत्यः वा इति सर्वं भवति किल, तादृशम्। यतोहि अत्र तु सर्वं स्पष्टमेव, रामायणमेव लिखितवान्, रामं स्मृत्वा एव लिखितवान्। मरा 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 इति रामनाममेव सः जप्तवान्। अतः रामः एव तस्य इष्टदेवः। किन्तु रामायणे मङ्गलश्लोकरचना, रामस्य प्रार्थना नास्ति। कथं प्रारभ्यते रामायणं? तपस्वाध्यायनिरतं तपस्वी वाग्विदाम्बरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवम्। मुनिपुङ्गवं नारदं वाल्मीकिः एवं परिपप्रच्छ इति प्रश्नेन रामायणस्य प्रारम्भः भवति। अतः वस्तुनिर्देशनं जातं तत्र। एतत् सर्वं नाटकेषु भवति, तथापि मया केवलं सूचनाय उक्तमस्ति। रामनामजपं कृतवान् अतः एवं ब्रह्मणः शक्तिं प्राप्य कथां लिखितवान्, रामभक्तः एव इति मया अस्माभिः निश्चीयते। पुनः अध्यात्मरामायणे एकत्र सः वदति, अहं ते रामनामश्च, रामः वाल्मीकिं तत्र सम्मिलति, तत्र गच्छति, तयोः संयोगः भवति तत्र। तदानीं सः सम्मेलने वदति, वाल्मीकिः कृतज्ञतापूर्वकं वदति, अद्य त्वामहं पश्यामि हे राम, तदानीं तव नाम मया स्मृतमासीत् इति साक्षात् पश्यामि अहम् अतीति सः बहु आनन्देन वदति। अस्तु, अधुना काव्यत्वस्य अहम् उक्तवती किल, ह्यः अस्माभिः चर्चितमासीत्, कुतः कविविषयं वदामः इति अत्र आहूय, भवन्तः सर्वे अत्र आहूय, भवतः सर्वान् अहं कुतः रामायणचर्चां करोमि, कुतः वाल्मीकिचर्चा अधिका नास्ति वा इत्युक्ते, वाल्मीकिः रामायणे सर्वत्र व्याप्तः अस्ति। कविः स्वस्य काव्ये सर्वत्र व्याप्नोति, सर्वत्र व्याप्य स्थितः भवति। अतः अत्र रामायणस्य विशेषान् अपि जानीमः चेत् अस्माकम् आनन्दः भवति। कविम् एव वयं जानीमः, न तु काव्यं पृथक्तया अथवा कविं पृथक्तया ज्ञातुम् अत्र अवसरः न भवति इति अत्र केवलं स्पष्टतार्थं वदामि। अत्र हृदयस्पर्शत्वगुणः अस्ति। रामायणम् उद्घाटयामः, एकवारं किञ्चित् पठामः, तदानीं तत्र हृदय सर्वम् आप्लावितं भवति आनन्देन। तत्र रामायणे सः गुणः अन्तर्भवति। सरला शैली भवति। यः कोऽपि संस्कृतज्ञाः, संस्कृतार्थिनः ये प्रारम्भिकाः सन्ति, ते सर्वदा पृच्छन्ति, किं पठामः वयं? अस्तु, रामायणं पठन्तु इति वदामि अहं। रामायणं कालिदासान् पठामः, कवीन् पठामः इति ते चिन्तयन्ति, कादम्बरीम् उद्घाटयन्ति, पठामि इति कृत्वा। तत् सर्वं मास्तु। केवलं रामायणं पठित्वा एव आनन्दः प्राप्यते। तत्र सरला शैली वर्तते। श्लोकाः सरलशब्दैः घटिताः सन्ति, प्रसादगुणः अपि अस्ति। अतः रामायणपठने प्रारम्भिकाणां कृते अपि कोऽपि क्लेशः न भवति। केवलं सन्धिविच्छेदं विभक्तिः विभक्तिः जानन्ति चेत् अवश्यं रामायणं पठितुमर्हन्ति इति। तत्र वस्तुरसव्यञ्जका अस्ति शैली। पदानि पठामः, तदानीं वस्तुनः अस्माकम् अक्षिपुरतः संस्थितिः भवति, तादृशी शक्तिरस्ति तत्र। सहजा प्रवाहशीला भाषा, ललितानि सरलानि च पदानि सन्ति। भाव उद्वेगपूर्णः नाम इमोशनल् वर्तते। रामायणं सर्वम् इमोशनल् वर्तते तत्र। अतः एव अस्माकम् आनन्दः भवति। तत्र केवलं कथा न उच्यते, एवं रामः आगतवान्, एवमेवं कृतवान्, एवं गतवान् इति न उच्यते। तदानीं रामं दृष्ट्वा दशरथः एवं विचिन्ता, तस्य अश्रूणि नेत्राभ्यां अश्रूणि आगच्छन्ति स्म इति सर्वं वर्णितं भवति। तत् पठित्वा अस्माकमपि अक्षि पूर्णे भवतः। अस्तु,
अत्र कवितायां धाराशुद्धिः वर्तते। धारा नाम क्वचिदपि विच्छिन्नं न भवति। वयं पठन्तः गच्छामः अग्रे चेत् अग्रे नयति अस्मान् तत् काव्यं। हस्तं गृहीत्वा अग्रे नयति। एवं माधुर्यभरितापि अस्ति। अकृत्रिमा, कुत्रापि कृत्रिमता नास्ति। एवं बहु शब्दाडम्बरो वा कुत्रापि प्रदर्शनं न भवति। रामायणे सहजत्वं वर्तते। कथाकथनशैली अस्ति। कथा यथा उच्यते तादृशं नेरेशन् इति उच्यते आङ्ग्ले, तादृशं भवति। अत्र मुख्यरसः नाम करुणः अस्ति। एषः विषयः बहु मुख्यः विषयः। अधुना आरभ्य काव्यत्वचर्चायाम् अयं मुख्यविशेषः। करुणः अङ्गीरसः अस्ति। अङ्गरसाः के भवितुमर्हति, अन्ये सर्वे शृङ्गारवीरादयः अङ्गरसाः। कथम् अस्माभिः ज्ञायते करुणः अङ्गीरसः इति? मया उच्यते वा, भवद्भिरुच्यते वा? न, साक्षात् आनन्दवर्धन वचनमनुसृत्य। आनन्दवर्धनः कः? सः ध्वन्यालोकं लिखितवान्, काव्यशास्त्रं स लिखितवान्। अलङ्कारिकाः इति उच्यन्ते ते, ये काव्यशास्त्र काव्यस्य केवलं काव्यं पठित्वा आनन्दः न, काव्यविषयान् ये वदन्ति ते शास्त्रज्ञाः सन्ति। यथा सैन्स् इति उच्यते किल, दिस् इस् काव्य सैन्स्, तादृशं लिखितवान्। सः उक्तवान् रामायणे करुणरसः वर्तते। अङ्गीरसः नाम मुख्यरसः अथवा प्रधानरसः इति। कालिदासोऽपि उक्तवान् एवमेव। एवं रामायणस्य एतत् सर्वं पठितुं शक्यते। श्लोकत्वमापद्यत यस्य शोकः, इयं पङ्क्तिः मुख्या पङ्क्तिः अस्ति अत्र। श्लोकत्वमापद्यत यस्य शोकः। शोकः कुत्र शोकः आसीत्? क्रौञ्चपक्षीं दृष्ट्वा सः महान्तं पीडाम् अनुभूतवान्, तत्रैव शोकः जातः। अतः सः शोकः श्लोकत्वम् आगतः। पश्यन्तु, दिस् इस् द काल्ड् वर्ड् प्ले, पन् इति उच्यते किल, वर्ड् प्ले, शब्दक्रीडा अस्ति अत्र। अस्तु, प्रसादगुणः, माधुर्यम्, अर्थालङ्काराः, अत्यधिकम् उपमा। एकमेव अहम् उपमां वक्तुम् इच्छामि अत्र। अकर्दममिदं तीर्थं भरद्वाजनिशामया रमणीयं प्रसन्नाम्बु सन्मनुष्य मनो यथा। पश्यन्तु, वाल्मीकि तत्र गच्छति, तमसा नदीतीरे भ्रमति। इतस्ततः आनन्दितः सन् सः इतस्ततः पश्यन् सः भ्रमति। तदानीं वदति, इदं तीर्थं पश्य हे भरद्वाज, निशामया नाम पश्य, रमणीयं प्रसन्नाम्बु। तावत्पर्यन्तं वदति चेत् ओके, सर्वैः ज्ञायते, ओके रमणीयं जलं कथमस्ति इति सर्वे जानीमः। दृष्ट्वा अन्तः सर्वं दृश्यते, स्पष्टं दृश्यते अधः किं किम् अस्ति इति, तादृशं किमपि तीर्थं स्यात् इति। किन्तु सः तत्र न विरमति। स किं वदति, सन्मनुष्य मनो यथा। सन्मनुष्यः नाम यः उत्तमः मनुष्यः वर्तते, उत्तमः नरः, सज्जनपुरुषः, तस्य मनः यथा निर्मलं भवति तादृशं। पश्यन्तु, एतादृशाः उपमालङ्कारभरितं रामायणमस्ति। एषः एक एव मया अत्र उक्तः। पुनः शब्दालङ्काराः सन्ति। छन्दः प्रायः अनुष्टुप्, प्रायः न अत्यधिकम् अनुष्टुप् छन्दः एव उपयुक्तम्। पुनः उपजातिः त्रिष्टुप् जगति अतिजगति क्वचित् दृश्यते, सर्ग अन्ते दृश्यते। तस्य अपि प्रयोजनमस्ति। यतोहि रामायणपारायणं वयं कुर्मः चेत् पठन्तः गच्छामः। अस्माकं व्योमा ब्रदर्स् अपि रामायणपारायणं कृतवन्तः। व्योमा संस्कृतपाठशाला यूट्यूब् चैनल् मध्ये रामायणमिति टङ्कयन्तु, अवश्यं तत्र प्राप्यते। तत्र पश्यन्तु, बहवः सर्गाः भवन्ति। एवं रन्निङ्ग् टेक्स्ट् भवति। सर्वम् अनुष्टुप् पठन्त क्वचित् किञ्चित् झटिति परिवर्तनं भवति। तदानीं वयं जानीमः सर्गान्तः अभवत् इति। तेन उपजातिः त्रिष्टुप् जगति अतिजगति तत्र प्रयुज्य मध्ये अपि प्रयुज्यते। तादृशं तथा नास्ति, अन्ते एव प्रयुक्तः इति नास्ति, मध्ये अपि प्रयुक्तमस्ति, किन्तु अधिकः अनुष्टुप् छन्दः। अयं विषयः मुख्यः। तत्र कः विषयः? करुणरसः इति, प्रसादगुणः इति, छन्दः अनुष्टुप् छन्दः इति सर्वमुख्याः विषयाः। अस्तु, वर्णनं कस्य कृतम् इति एकवारं पश्यामः। उत्तमं वस्तुवर्णनं सहजं सर्वमस्ति, सर्वं यत्किञ्चित् अस्ति पूरस्य। रामायणं विस्तृतं काव्यं वर्तते, बहवः सन्दर्भाः अपि सन्ति।
रात्रेः वा एकदिनस्य वा कथा नास्ति तत्र। अतः व्यापृतं वर्तते, वर्णनं बहु विस्तारितं वर्तते। तत्सर्वम् अवश्यं भवन्तः पठन्तु, तत्सर्वं लिखितमस्ति। एवम् उदाहरणसहितं मया दत्तमस्ति, वर्णनं कुत्र कुत्र कथम् अस्ति इति। मन्दाकिनी नदीं नाम गङ्गानद्याः वर्णनमस्ति, तीरानां वर्णनमस्ति, रात्रेः वर्णनमस्ति, पर्वतस्य वर्णनमस्ति, सर्वं पादपाः, पत्रपुष्पाणि, सर्वं यत् यत् रम्यमस्ति तत्सर्वं रम्यतया वर्णितमस्ति। प्रनत्त इव पर्वतः मारुतोद्धूतशिखरैः प्रनत्त इव पर्वतः पादपे पत्रपुष्पाणि। एवं पर्वतः यथा नृत्यति तादृशं भाति इति सर्वं वर्णितमस्ति, अवश्यं पठन्तु। पुनः समकालिकसामाजिकस्थितिपरिस्थितयः कथम् आसन् इति सर्वम् उक्तमस्ति अत्र। राजव्यवस्था आसीत्, दशरथः महाराजा आसीत्, रामः तस्य पुत्रः, तेषामेव कथा। अतः युद्धाः, सैन्यं, रावणः आगच्छति मध्ये, तस्य लङ्कानगरविशेषाः सन्ति, तत्सर्वं वर्णितमस्ति। मध्ये अयोध्यानगरस्य लङ्कानगरस्य मुख्यतया मध्ये मध्ये यत् रामः गच्छति तत्र तत्र अरण्येपि वनवासिनामपि वर्णनमस्ति, तत्सर्वमस्ति। ये बहवः जीविनः मध्ये आगच्छन्ति तेषां सर्वेषां वर्णनमस्ति। यज्ञानाम् आचरणं भवति स्म इति। देवैः सह, यतोहि दशरथः युद्धाय गच्छति इन्द्रेण सह, इन्द्रस्य युद्धः प्रचलति स्म राक्षसैः। तत्र गत्वा दशरथः साहाय्यमाचरतः देवमनुष्याणां सत्सम्बन्धः अपि आसीत्। वर्णव्यवस्था सर्वसक्रमा आसीत्, जनाः अपि धर्मबद्धाः सर्वं जीवनम् अनुसरन्ति स्म। युद्धे धनुर्बाणानां प्रयोगः आसीत्, रथाः सर्वे यानरूपेण रथाः आसन् इति। समकालिकसामाजिकपरिस्थितयः सर्वं लिखितं, भवन्तः अवश्यं पठन्तु, सामग्री अवश्यं दीयते। धार्मिकप्रवृत्तिः आसीत् समाजे। स्त्रीणां कथमासीत्, अधुना जनाः वदन्ति स्त्रीणां तस्मिन् काले, पूर्वकाले स्त्रीणां स्वातन्त्र्यं नासीत् इति। अत्र पश्यन्तु, कुटुम्बे मुख्यभूमिका स्त्रीणामेव आसीत्। कस्याः कारणेन रामः वनं गतवान्? कैकेय्याः कारणेनैव। कैकेयी इति स्त्री एव वर्तते, तस्याः वचनस्य शक्तिः आसीत् किल, अतः स्त्रियः किन्तु सर्वे कैकेयी सदृश्यः स्त्रियः नासन्, धर्मशीलाः अपि आसन्, पाण्डित्यपूर्णाः आसन्। ताः पठन्ति स्म, नीति कोविदाः अपि भवन्ति स्म। एवं पुनः पुरुषार्थचतुष्टयं नाम धर्मार्थकाममोक्षाणां स्वस्थितिरस्ति, सम्यक् अस्ति, सन्तुष्टाः जनाः आसन्। राजा प्रजाभिप्रायम् अज्ञात्वा किमपि न आचरति स्म। अवश्यं प्रजानाम् अनुकूलमेव तस्य राज्यपालना प्रचलति स्म। नगराणि विकसितानि आसन्, विलासजीविनः। तत्र रामायणे बालकाण्डे पञ्चमसर्गे वा षष्ठसर्गे वा आगच्छति, जनानां स्थितिः तत्र वर्णिता अस्ति, अवश्यं पठन्तु। पुनः तपस्विनः अपि आसन्, ते तपः आचरन्ति स्म। व्यवसायः अपि आसीत्, कृषिव्यवसायः नाम क्षेत्रकार्यं सर्वं, क्रापिङ्ग्, फार्मिङ्ग् तत्सर्वमपि आसीत्। पुनः शकुनेषु विश्वासः अस्ति। एवं सीता वदति, यदा हनुमान् आगच्छति तस्मात् पूर्वं सा न जानाति हनुमान् अत्र एव अस्ति इति। सा वदति, मम दक्षिण अक्षि स्फुरति इति। तादृशं सर्वं शकुनानां पक्षिणामपि सर्वं शकुनशास्त्रे विश्वासः आसीत्। अस्तु, अन्यकवीनाम् अभिप्रायान् पश्यामः। सदूषणापि निर्दोषः, सखरापि सुकोमला। एवं सर्वं पठन्तु भवन्तः। अग्रे यामः। आनन्दवर्धनस्यापि भोजस्य वचनं वदामि। स किं वदति, भगीरथः गङ्गामानीतवान् भूमौ। किं तां गङ्गाम् उपयुज्य वयं पितॄणां तर्पणं न कुर्मः किल? तादृशमेव रामायणकथां वाल्मीकिः रचितवान्। अहं नूतनतया तत् न रचयामि, तां कथां न रचयामि, किन्तु तथापि तत् उपयुज्य मम कार्यम् अहं रचयामि इति स वदति। एवम् आनन्दवर्धनः अपि तदेव लिखितवान्। एषः श्लोकः बहु मुख्यः, अवश्यं पठन्तु। काव्यस्यात्मा स एवार्थः तथा चादिकवेः पुरा, क्रौञ्च द्वन्द्वयोगोत्थः शोकः श्लोकत्वमागतः इति। पुनः अयमपि तदेव वदति। शार्ङ्गधरः अपि किमपि उक्तवान्,
पुनः पश्चात्कालिकेषु प्रभावः तु रामायणस्य अनन्तप्रभावः अस्ति। महाभारते अपि रामोपाख्यानम् इति सर्वप्रथमं रामायणस्य पश्चात् महाभारतस्य एव नाम आगच्छति। श्वः वयं व्यासविषये पठिष्यामः। तत्र रामोपाख्यानम् इति किञ्चित् वर्तते। उपाख्यानानि बहूनि सन्ति तत्र एकम् अपरम् अन्यतमं वर्तते रामोपाख्यानं। तत् कुत्र आगच्छति? वनपर्वणि आगच्छति। पुनः भासः, कालिदासः, भवभूतिः, दिङ्नागः, भोजः, मुरारिः एतत् सर्वे स्वस्वकाव्यानि रामायणाधारेण रचितवन्तः। किं केवलं कथां स्वीकृत्य न, तत्र शैलीं, भाषां, अलङ्कारान्, सन्निवेशान् सर्वं तत्र ते आदर्शभूतेन स्वीकृत्य रचितवन्तः। अस्तु, कालिदासोपरि तु रामायणस्य महान् प्रभावः वर्तते। वाल्मीकिं तु स भगवान् एव मन्यते। भवभूतिरपि तेषां काव्येषु रामायणस्य प्रभावः साक्षात् एव दृश्यते। पठामः चेत् वयमपि जानीमः साक्षात् एव। अस्तु, परिशोधनानि। अत्र शोधगङ्गा इति किञ्चन स्थानं वर्तते। कुत्र वर्तते? अन्तर्जाले वा सर्वयोजन्यां वा वर्तते। तत्र गत्वा शोधगङ्गा इन्फ्लिब्नेट् इति कृत्वा टङ्कयन्ति चेत् आगच्छति। तत्र अहं पूर्वमेव अन्विष्य भवद्भ्यः एतत् लिङ्क् दत्तवती, सङ्केतं। तत्र पश्यन्तु वाल्मीकि उपरि किं किम् अस्ति इति नोदनं कृत्वा द्रष्टुं शक्नुवन्ति। पुनः उपलब्ध गीता प्लस् श्रीमद् रामायणं हिन्दी भाषायाम् अस्ति। तत्र शोधगङ्गायामपि किं भवति, अत्रापि केवलम् आङ्ग्लभाषायां वा हिन्दी भाषायामेव सर्वम् उपलभ्यते इति अहं न वदामि। अन्यापि भाषाः सन्ति। प्रायः यदि भाग्यं भवति चेत् भवतां मातृभाषायामपि प्रादेशिकभाषायामपि प्रायः सामग्री प्राप्येत। अवश्यं पश्यन्तु। अस्तु, एतत् सर्वं दत्तं। पुनः पुराणेषु रामकथा कुत्र कुत्र आगता इति, ततः कृतेः महत्त्वं, रामायणाधारेण ये ग्रन्थाः, आध्यात्मिकग्रन्थाः सन्ति तेषां नाम अत्र दत्तमस्ति। अधुना प्रश्नाः सर्वे पूर्वमेव आगच्छन्ति वा? अस्तु, एवं डिस्कस् कुर्मः। पृच्छामि इति चिन्तितवती। एकं कार्यं करोमि, ऐ विल् स्टाप् द स्क्रीन् शेरिङ्ग् एण्ड् देन् आस्क् यू। अस्तु, अधुना प्रश्नवेला अस्ति। सर्वे सन्नद्धाः भवन्तु। You can write it. I will see the chat this time, or you can write in the question answers. प्रश्न समाधानं यत्र वर्तते तत्रापि अत्रापि chat मध्ये अपि लिखितुं शक्नुवन्ति। अहं chat उद्घाट्य स्थापयामि। अस्तु, प्रथमः प्रश्नः अस्ति, अध्यात्मरामायणे क्वचित् वाल्मीकिकथा उपलभ्यते, कुत्र इति, कस्मिन् काण्डे इति। एषः केवलं ओन्ली फॉर ए रिविजन। अस्तु, प्रश्न समाधानरूपेण नो चेत् अहमेव वदामि। अयोध्याकाण्डे 6ठ सर्गे अयं प्रसङ्गः आगच्छति वाल्मीकेः। पुनः प्रत्येकं डैश तमः श्लोकः गायत्री मन्त्राक्षरेण प्रारभ्यते रामायणे। नंबर ऑफ द श्लोकास् प्लीज टेल। तत्र अस्तु, अटेण्ड् पश्यामि किं लिखितं। 1000, एव्री 1000। वेरी गुड, करेक्ट। पुनः अग्रे गच्छामः। रामायणम् इतिहासः वा, महाकाव्यं वा, पुराणं वा, सर्वं वा? सर्वमस्ति। अस्तु अस्तु। रामायणे अंगिरसः प्रधानमुख्यरसः कः? अनिरुद्ध दधीच भ्राता। You can answer. विजया हेतिराजन भगिनी। रामायणे अंगिरसः कः? करुणः इति कनक भ्रात्रा उक्तम्। अस्तु, भगिन्या उक्तम्। अस्तु, पुनः अग्रे गच्छामः। रामायणे मुख्यच्छन्दः कः? मुख्यच्छन्दः कः? अनुष्टुप् छन्दः। करेक्ट, वेरी गुड।
डैश इति लौकिकसंस्कृतेः प्रथमः श्लोकः। लौकिकसंस्कृते सर्वप्रथमं तत् प्रारम्भं वदतु, श्लोकप्रारम्भं वदत। शब्दत्रयं मानिषाद, मानिषाद प्रतिष्ठा त्वमगम। अस्तु सत्यं। रामायणे करुणः अंगिरसः इति मुख्यतया कयोः द्वयोः कवयोः वचनमाश्रित्य अस्ति। Which two poets say that Karuna is the rasa, mukhya rasa in Ramayana? Kalidasa, अन्यः आनन्दवर्धनः। सत्यं सत्यं, वेरी गुड वेरी गुड। अस्तु, प्रश्नानां समयः मत्पक्षतः समाप्तः। अधुना अहं सर्वेषां हैंड्स् लो करोमि, लोवरिंग ऑल हैंड्स्। अधुना प्रश्नाः सन्ति चेत् भवन्तः हस्तम् उत्थापयितुं शक्नुवन्ति। अत्र क्वेश्चन् आन्सर् अत्रत्य काण्डः खण्डनयोः मध्ये व्यत्यासः अस्ति वा? काण्डः खाण्डः न, खण्डः किमपि नास्ति, काण्डः इत्येव अस्ति। रामायणे तु काण्डानामेव अस्ति प्रस्तावः। ह्यस्तन प्रथमयाः कक्ष्याः मुद्रणं कुत्र लभ्यते? मुद्रणं ह्यः अहं दर्शितवती संस्कृत फ्रॉम home.in इत्यत्र लभ्यते। अहं दर्शयामि पुनः अद्य। प्रश्नाः सन्ति चेत् पृच्छन्ति, ततः परम् अहम् अवश्यं दर्शयामि। सन्ति वा प्रश्नाः? केऽपि न उत्थापितवन्तः हस्तम्। अस्तु, अहं दर्शयामि। इदमस्ति स्थानम् अस्माकं सर्वयोजनस्थानम् इदमस्ति। अत्र एवं होम् वर्तते संस्कृत फ्रॉम home.in। अत्र एवम् आगच्छति, अस्मिन् वा नो चेत् अत्रापि अस्ति इंट्रोडक्शन टू फेमस पोएट्स इति संस्कृत पोएट्स इति अस्ति। तत्र नोदामः चेत् अयम् आगच्छति, अयं पुटः आगच्छति। अत्र अधः गत्वा अत्र लभ्यते। इदम् अयं प्रथमः पाठः अत्र अस्ति। एवं लॉगिन् भवितव्यं। प्लीज मेक श्योर दैट यू आर लॉग्ड इन बिफोर यू एक्सेस, ट्राई टू एक्सेस द कोर्स पेज। अस्तु, अत्र ध्वनिमुद्रणं चित्रमुद्रणमपि लभ्यते, ध्वनिमुद्रणमपि लभ्यते, प्रेजेंटेशन अपि लभ्यते पीपीटी रूपेण। अस्तु, प्रश्नाः? एकः प्रश्नः अस्ति। हरिप्रिया भगिनी किञ्चित् प्रष्टुप्तामस्ति, वदतु भगिनी। नमस्ते महोदये। अहं तत्र राघव यादवीयम् इति मया श्रुतं, किन्तु तद् रामायणस्य विषयं वा किमिति ज्ञातुम् इच्छामि। रामस्यापि कथा अस्ति, कृष्णस्यापि कथा अस्ति, राघव यादवीयम् इति। तत्र उच्यते श्लोकस्य यदि विपर्ययेन पठामः चेत् कृष्णकथा आगच्छति, ऋजु पठामः चेत् रामकथा आगच्छति इति। केन रचितं महोदय तत्? राघव यादवीयमिति द्रष्टव्यं, कविनाम न स्मरामि, काव्यमस्ति, तत्र लभ्यते, सर्वयोजन्यां लभ्यते तत् पुस्तकं। धन्यवादः। जनेव वीटिल् भ्राता वा भगिनी वा न जाने। उत्तररामचरितं वाल्मीकिया रचितं वा न वा? न, उत्तररामचरितं नाम काव्यमपि अस्ति, तत् तु भवभूतिना रचितमस्ति। उत्तरकाण्डः रामायणस्य वाल्मीकेः नास्ति इति अन्ये वदन्ति, किन्तु सम्प्रदायवादिनः तु वाल्मीकेः एव इति वदन्ति। आनन्दवर्धनाचार्याः आदि सर्वे पूर्वजाः सर्वे सर्वं समग्रं रामायणं वाल्मीकेः कृतिरेव इति मन्यन्ते। अतः अहं तत् प्रश्न प्रस्तौमि अस्माकं पाठे। सा चर्चा अस्ति, महती चर्चा अस्ति, किन्तु that is not relevant. अहं तु सम्प्रदायपक्षमेव अनुसरामि सर्वदा, अतः सम्प्रदायिकाः ये वदन्ति तदहं वदामि। ते तु तेषाम् अभिप्राये अधुनातनकाले अपि अस्माकं तेलुगुप्रान्ते कश्चन सामवेदं षण्मुखशर्मा आचार्याः सन्ति, ते अपि तस्मिन् उक्तवन्तः रामायणं सर्वं समग्रमस्ति इति। धन्यवादः। सुन्दरी सिद्धार्थ भगिनी।
संप्रदायकाराः इति कः अर्थः? संप्रदायकाराः के? संप्रदायकाराः संप्रदायिकाः नाम ये एवं धर्मं सनातनधर्मम् अवलम्बन्ते ते एव। अस्माकं पूर्वजाः भारतीयाः सनातनधर्म अवलम्बिनः ये भवन्ति ते यत् वदन्ति। यथा कालिदासम् अनुसरन्ति, आनन्दवर्धनम् अनुसरन्ति, वाल्मीकिम् अनुसरन्ति, यथा रामायणे उक्तं तादृशम् अनुसरन्ति, पुराणानि पठन्ति, तादृशाः। धन्यवादः। रामकृष्ण राव भ्राता। रघुवीर गद्यं केन विरचिता? रघुवीरगद्यं न जाने, द्रष्टव्यम्, एकवारं दृष्ट्वा वदिष्यामि। अत्र भ्राता श्री वेङ्कटाध्वरिः राघवयादवयस्य कर्ता इति सुधा सुकुमार भगिनी। विजया हेतिराजन भगिनी। रघुवीर गद्यं रिटन बाय वेदांत देशिकः। ओ वेदांत देशिक, धन्यवादाः भगिनी। रघुवीर गद्यं समाधानं, धन्यवादः। अस्तु, समयः अतीतः, क्षन्तव्याः। अस्तु, अद्य विरमामः। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिषाः। गोब्राह्मणेभ्यः शुभमस्तु नित्यं। लोकाः समस्ताः सुखिनो भवन्तु। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। धन्यवादाः। राम राम राम। पुनः श्वः कक्षा भविष्यति, अवश्यम् आगच्छन्तु, मिलिष्यामः। तावत् शुभमस्तु सर्वेषां। नमो नमः। राम राम राम। राम राम राम।